हरि ओम्। आरो सूर्य श्रोतॄणां सर्वेषां स्वागतं। सर्वेभ्यः नमः। व्यासविरचित महाभारतान्तर्गत विष्णुसहस्रनामस्तोत्रम्। एतस्यापि प्रतिपदार्थं पूर्वं वयं कृतवन्तः। तत्र मम विद्यार्थिनः पृष्टवन्तः इति। तत्र कोविड् समये एतस्य मुद्रणम् आसीत्। तस्यापि कानिचन सेलेक्टेड् आडियोस् अत्र आरोसूर्य मध्ये अप्लोड् कुर्वन्तः स्मः। एतदपि उपयोगं कुर्वन्तु इति प्रार्थये। एतस्य मूलं शङ्करभाष्यं, किन्तु अर्थकथनसमये व्याकरणविषये किमपि विशेष अवधानं किमपि नासीत्। बालाः सरलसंस्कृतेन एतस्य अवगमनं प्राप्नुयुः, ते अवगच्छन्तु इति एव प्रयत्नः आसीत्। अतः तेलुगु वाळ्ळु कूडा यत्किञ्चित् संस्कृतज्ञानमस्ति चेदपि ఏమాత్రం సంస్కృత జ్ఞానం ఉన్నవాళ్ళు కూడా ఇది అర్థం చేసుకోగలరు, వాళ్ళు కూడా వినే ప్రయత్నం చేయొచ్చు. అందుకని ఈ విష్ణు కానీ అద్భుతంగా ఉందండి ఇది కూడా. అందుకని విష్ణు సహస్రనామ స్తోత్రం కూడా అందరూ కూడా ఆదరిస్తే చాలా బాగుంటుంది. శంకరాచార్యుల గారి భాష్యం ఆధారంగా చేసుకున్నాం కనుక ఇందులో అక్కడక్కడ ఉపనిషత్తుల విషయం, వేద విషయాల్లో కూడా చర్చలు వచ్చాయి. శృతి స్మృతి రెండు కూడా తలుచుకుంటూ చేశాము. కాకపోతే పిల్లలతోటి చర్చిస్తూ జరిగినట్టుగా ఉంటాయి. అక్కడక్కడ కొంచెం ఏదో కాస్త వినోదంగా మాట్లాడుకున్నవి ఉంటాయి. వాళ్ళు అడిగిన వాటికి సందేహాలు నివృత్తి చేసినవి ఉంటాయి. అందుకని సాధారణంగా ఇది కూడా అందరూ కూడా ఆస్వాదించగలరు, మీ అందరికీ ఉపయోగపడాలి అని కోరుకుంటూ ఇది కూడా పంపిస్తున్నాము. శ్రద్ధగా వినగలరు. నమో నారాయణాయ. ధర్మకృద్ధర్మి సదసదక్షరమక్షరం అవిజ్ఞాతా సహస్రాంశు విధాతా కృతలక్షణః ఇది వయం పూర్వం పఠితవంతః. తత్ర విభాగः ధర్మగుప్ అనంతరం ధర్మగుప్ ధర్మకృత్ इति. कुत्रचित् धर्मकृत् इति पदं पूर्वम् आसीत् इति वयं गतसप्ताहे वयं चर्चितवन्तः. धर्मगुप् इत्युक्ते धर्मं रक्षति. ओके, अतः धर्मकृत् इत्युक्ते धर्मकार्याणि करोति. धर्मी इत्युक्ते धर्मस्वरूपः. ओके, सत् असत् वयं पूर्वं चिन्तितवन्तः खलु. सत् अपि भगवानेव, असत् अपि भगवानेव. असत् इत्युक्ते माया इति चिन्तयतु, अथवा मेटीरियल् थिङ्ग्स् इति चिन्तयतु, तदपि सः एव इति वयं पठितवन्तः. अनन्तरं क्षरम् अक्षरम् अपि. क्षरम् इत्युक्ते नाशनं भवति, अक्षरम् इत्युक्ते नाशनं न भवति. इत्युक्ते नाशनं कः भवति इत्युक्ते सृष्टि दृष्ट्या सः नाशनं प्राप्नोति इति. यतः सः धर्मं पालयति इति कारणात्. ओके, स्वतः स्वभावः तु अक्षरः, तस्य नाशनं नास्ति इति. अविज्ञाता इत्युक्ते तत्र कर्तृत्वादि प्रभावः तस्मिन् न भवति. सः कार्यं करोति, किन्तु सः कर्ता इति प्रभावः तस्य उपरि न भवति. इत्युक्ते कः अर्थः? यदि कार्यं करोति, कार्यस्य सत्कार्यं चेत् एकः प्रभावः, तद् दुष्कार्यं चेत् अन्यः प्रभावः भवति किल. अतः एतस्य उपरि यद्यपि एषः कार्यं करोति, तथापि तस्य कार्यस्य इन्फ्लुयेन्सेस् इत्युक्ते प्रभावः तस्मिन् इत्युक्ते तस्य उपरि न भवन्ति. अतः सः अविज्ञाता इति. सहस्रांशुः इत्युक्ते सहस्र किरणाः, किरणवान् इत्युक्ते प्रकाशवान् इति वयम् अनन्त इति पठितु. विधाता इत्युक्ते सर्वं सः धरति, सर्वं सः वहति. ఇట్లా అన్నిటిని మోసేవాడు.
सृष्टिमपि करोति इति। कृतलक्षणः इत्युक्ते तत्र तस्य केचन भगवतः लक्षणानि इति केचन लक्षणानि सन्ति। लक्षणस्वरूपः इति 51 श्लोकः समाप्तः। 52 गभस्ति नेमिः सत्वस्थः सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवभृत् गुरुः। स्पष्टमस्ति वा? गभस्ति नेमिः इत्युक्ते गभस्तिः इत्युक्ते अत्र नेमिः इत्युक्ते पुनः किरणाः इति। अत्र गभस्तिः इत्युक्ते बहु तेजोमान् किरणवान् सूर्यः इति। ओके, तेजोमण्डलमध्ये सूर्यः अपि एषः भगवान् एव। सत्वस्थः, सत्वम् इति शब्दस्य अर्थद्वयम् अस्ति। सत्वगुणम् इति एकः अर्थः अस्ति, तत् एतत् एक्सिस्टेन्स् अस्ति इति अपि एकः अर्थः अस्ति। ओके, अतः सत्वस्थः इत्युक्ते अत्र अर्थद्वयम्। सत्वगुणप्रधानः इति कृत्वा एकः सत्वः इति। ओके, प्राणी इति एकः। प्राणी इत्युक्ते सः कीदृशः प्राणी? सत्वगुणयुक्तः प्राणी, अतः सः सत्वस्थः। सिंहः इत्युक्ते सिंहसदृशः। अत्र शङ्करभाष्ये वदन्ति सिंहः इति शब्दस्य नृसिंहः इति अर्थं स्वीकर्तुं शक्यते इति साक्षात् शङ्कराचार्यः वदति। तत्र किमर्थम् इत्युक्ते एकं श्रुतिप्रमाणं दर्शयति। यतः भामा इति प्रयोगः यत्र अस्ति तत्र सत्यभामा इति अर्थः आरोपितः अस्ति। सत्यभामा इति यत्र वक्तव्यं तत्र कदाचित् केवलं भामा इति प्रयोगः अस्ति। भामा इत्युक्ते सत्यभामा इत्येव अर्थः। तथा सिंहः इत्युक्ते नृसिंहः इति एव अर्थः इति शङ्कराचार्यः पुराणमपि तत्र प्रमाणं दर्शयति, श्रुतिप्रमाणं दर्शयति। ओके, अतः तस्य वाक्यमपि पठामि वा? श्रोतुम् इच्छन्ति वा? श्रुतिप्रमाणवाक्यमपि पठामि। भूतेन सत्त्वे देवश्चेति सर्वप्राणिषु तिष्ठतीति नृसिंह। नृ शब्दलोपेन सत्यभामा भामा इतिवत् सिंहः इति शङ्कराचार्यस्य वाक्यम्। अवगतं वा? ओके, मम कस्यापि वीडियो न दृश्यते। अत्र वाक्यं पुनः वदामि, शृणोतु। शङ्कराचार्यस्य अत्र वाक्यमस्ति नृ शब्दलोपे। नृ इति शब्दः तत्र नास्ति, तस्य शब्दस्य लोपः। उदय भवान् म्यूट् करोतु। ओके, नृ इति शब्दलोपेन ओके सत्यभामा भामा इति वत् इत्युक्ते भामा इति प्रयोगे सत्यभामा इति यथा वयम् अर्थं स्वीकुर्मः तथा एव सिंहः इत्यस्य नृसिंहः नरसिंहः इति अर्थं स्वीकर्तुं शक्यते इति शङ्कराचार्यस्य भाष्यम्। ओके, अतः अत्र सिंहः इति कथनेन नृसिंहः इति नरसिंहावतार भगवन्तं वयं स्वीकर्तुं शक्नुमः इति आचार्यस्य कथनम्। भूतमहेश्वरः इत्युक्ते भूतानां प्राणिनां सर्वेषामपि उपरि ईश्वरः इति अत्र अस्ति। भूतानां प्रभुः इति, प्राणिनां सर्वेषामपि प्रभुः। अन्यदपि शङ्कराचार्यस्य कथनम् अस्ति। भूतशब्दस्य
सत्यम् इत्यपि अर्थः अस्ति इति ते वदन्ति। तथा अस्ति चेत् सत्यस्वरूपः ओके सर्वेषाम् उन्नतस्तरे सः अस्ति, सत्यस्यापि उच्चतरस्तरे सः अस्ति इति तस्य कथनम्। आदिदेवः आदिदेवः इत्युक्ते किम्? आदानम् इति शब्दस्य अर्थः आनयति अथवा मेलयति इति एकः अर्थः अस्ति इति अत्र। अतः आदिदेवः इति शब्दस्य सर्वान् भूतान् स्वस्मिन् అంటే తన యందు सर्वाः प्राणीः स्वस्मिन् स्थापयति इति एकः अर्थः आदिदेवः इति शब्दस्य। अपरः अर्थः अस्ति देवानां सर्वेषामपि आदिः आरम्भः प्रप्रथमदेवः इति अर्थद्वयम्। अवगच्छति वा? स्पष्टमस्ति वा? आदानम् इति यदि अर्थं स्वीकरोति सर्वान् आनयति तस्मिन् स्वस्मिन् स्थापयति इति एकः अर्थः। ओके आदिदेवः देवानां सर्वेषामपि आदिः आरम्भकः इति अर्थद्वयम् अस्ति आदिदेवः इति शब्दस्य। महादेवः